कृष्ण गोविंद हरे मुरारी हे नाथ नारायण वासुदेव अनंत वैकुंठ मुकुंद कृष्ण अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति गोविंद दामोदर माधवेति गोविंद दामोदर माधवेति। जय श्रीमन्नारायण। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय। अथ तृतीयोऽध्यायः। राजोवाच निशम्य देवस्वभटोपवर्णितं प्रत्याह किं तान् प्रतिधर्मराजः। एवं हताज्ञो विहतान् मुरारेर्नैदेशिकैर्यस्य वशे जनोऽयं यमस्य देवस्य न दण्डभङ्गः कुतश्च नरसे श्रुतपूर्व आसीत्। एतन्मुने पृच्छति लोकसंशयं न हि त्वदन्य इति मे विनिश्चितम्। श्रीशुक उवाच भगवत्पुरुषैराजन् याम्याः प्रतिहतोद्यमाः पतिं विज्ञापयामासुर्यमं संयमनीपतिं। यमदूता ऊचुः कति सन्तीह शास्तारो जीवलोकस्य वै प्रभो त्रैविध्यं कुर्वतः कर्म फलाभिव्यक्तिहेतवः। यदि स्युर्बहवो लोके शास्तारो दण्डधारिणः कस्य स्यातां न वा कस्य मृत्युश्चामृतमेव वा। किन्तु शास्त्रिबहुत्वे स्यात् बहूनामिह कर्मिणां शास्त्रित्वम् उपचारो हि यथा मण्डलवर्तिनाम्। अतस्त्वमेको भूतानां शेश्वराणामधीश्वरः शास्ता दण्डधरो नृणां शुभाशुभविवेचनः। तस्य ते विहतो दण्डो न लोके वर्ततेऽधुना चतुर्भिरद्भुतैः सिद्धैराज्ञाते विप्रलम्बिता। नीयमानं तवादेशात् अस्माभिर्यातना गृहान् व्यमोचयन् पातकिनं छित्त्वा पाशान् प्रसह्यते। तांस्ते वेदितुमिच्छामो यदि नो मन्यसे क्षमं नारायणेत्यभिहिते मा भैरित्याययुर्द्रुतम्। श्रीशुक उवाच इति देवः सापृष्टः प्रजासंयमनो यमः प्रीतः स्वदूतान् प्रत्याह स्मरन् पादाम्बुजं हरेः। यम उवाच परो मदन्यो जगतस्तस्थुषश्च ओतं प्रोतं पटवद् यत्र विश्वं यदं सतोऽस्य स्थितिजन्मना सा नश्योतवद् यस्य वशे च लोकः। यो नामभिर्वाचि जनान्निजायां बध्नाति तन्त्यामिव दामभिर्गाः। यस्मै बलिं त इमे नाम कर्म निबन्धबद्धाश्चकिता वहन्ति। अहं महेन्द्रो निरितिः प्रचेताः सोमोऽग्निरीशः पवनोऽर्को विरिञ्चः। आदित्यविश्वे वसवोऽथ साध्या मरुद्गणा रुद्रगणाः ससिद्धाः। अन्ये च ये विश्वसृजो मरेशा भृग्वादयो स्पृष्टरजस्तमस्काः। यस्येहितं न विदुः स्पृष्टमायाः सत्त्वप्रधाना अपि किं ततोऽन्ये। यं वै न गोभिर्मनसा सुभिर्वा हृदा गिरा वा सुहृतो विचक्षते। आत्मानमन्तर्हृदि सन्तमात्मनां चक्षुर्यथैवाकृतयस्ततः परम्। तस्यात्मतन्त्रस्य हरेरधीसितुः परस्य मायाधिपतेर्महात्मनः। प्रायेण दूता इह वै मनोहराश्चरन्ति तद्रूपगुणस्वभावाः। भूतानि विष्णोः सुरपूजितानि दुर्दर्शलिङ्गानि महाद्भुतानि
रक्षन्ति तद्भक्तिमतः परेभ्यो मत्तश्च मर्त्यानथ सर्वतश्च धर्मं तु साक्षात् भगवत् प्रणीतं न वै विदुर्ऋषयो नापि देवाः न सिद्धमुख्या असुरा मनुष्याः कुतश्च विद्याधरचारणादयः स्वयंभूर्नारदः शम्भुः कुमारः कपिलो मनुः प्रह्लादो जनको भीष्मो बलिर्वैयासकिर्वयं द्वादशैते विजानीमो धर्मं भागवतं भटाः गुह्यं विशुद्धं दुर्बोधं यं ज्ञात्वा मृतमश्नुते एतावानेव लोकेऽस्मिन् पुंसां धर्मः परः स्मृतः भक्तियोगो भगवति तन्नामग्रहणादिभिः नामोच्चारणमाहात्म्यं हरेः पश्यत पुत्रकाः अजामिलोऽपि येनैव मृत्युपासादमुच्यत एतावतालमगनिर्हरणाय पुंसां संकीर्तनं भगवतो गुणकर्मनाम्नां विकृष्य पुत्रमगवान् यदजामिलोऽपि नारायणेति म्रियमाण इयाय मुक्तिं प्रायेण वेद तदिदं न महाजनोऽयं देव्या विमोहितमतिर्बत माययालं त्रय्यां जडीकृतमतिर्मधुपुष्पितायां वैतानिके महति कर्मणि युज्यमानः एवं विमृश्य सुधियो भगवत्यनन्ते सर्वात्मना विदधते खलु भावयोगम् ते मेन दण्डमर्हन्त्यथ यद्यमीषां स्यात् पातकं तदपि हन्त्युरुगायवादः ते देवसिद्धपरिगीतपवित्रगाथा ये साधवः समदृशो भगवत्प्रपन्नाः तान्नोपसीदत हरिर्गदयाभिगुप्तान्नैषां वयं न च वयः प्रभवाम दण्डे तानानयध्वमसतो विमुखान् मुकुन्द पादारविन्दमकरन्दरसादजस्रम् निष्किञ्चनैः परमहंसकुलैरसज्ञैर्जुष्टाद् गृहे निरयवर्त्मनि बद्धतृष्णान् जिह्वा न भक्ति भगवद्गुणनामधेयं चेतश्च न स्मरति तच्चरणारविन्दम् कृष्णाय नो नमति यच्छिर एकदापि तानानयध्वमसतो कृतविष्णुकृत्यान् तत्क्षम्यतां स भगवान् पुरुषः पुराणो नारायणः स्वपुरुषैर्यदसत्कृतं नः स्वानामहो न विदुषां रचिताञ्जलीनां क्षान्तिर्गरीयसि नमः पुरुषाय भूम्ने तस्मात् संकीर्तनं विष्णोर्जगन्मङ्गलमंहसां महतामपि कौरव्य विद्यैकान्तिकनिष्कृतिं शृण्वतां गृणतां वीर्याण्युद्दामानि हरिर्मुहुः यथा सुजातया भक्त्या शुद्धेन्नात्मा व्रतादिभिः कृष्णाङ्घ्रिपद्ममधुलिण न पुनर्विसृष्ट माया गुणेषु रमते वृजिनाभयेषु अन्यस्तु कामहत आत्मरजः प्रमार्ष्टुम् ईहेत कर्म यत एव रजः पुनः स्यात् इत्थं स्वभर्तृगदितं भगवन्महित्वं संस्मृत्य विस्मितधियो यमकिङ्करास्ते नैवाच्युताश्रयजनं प्रतिसङ्कमाना द्रष्टुं च बिभ्यति ततः प्रभृति स्म राजन् इतिहासमिमं गुह्यं भगवान् कुम्भसम्भवः कथयामास मलय आसीनो हरिमर्चयन् हरिः ओम तत्सद् श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे यमपुरुषसंवादे तृतीयोऽध्यायः श्रीबालकृष्णचरणार्पणमस्तु। ॐ नमो भगवते वासुदेवाय कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। जय श्रीमन्नारायण। कृष्ण गोविंद हरे मुरारी हे नाथ नारायण वासुदेव अनंत वैकुंठ मुकुंद
वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेती गोविंद दामोदर माधवेती गोविंद दामोदर माधवेती